श्रीमदखिलमहीमण्डलमण्डनधरणिधरमण्डलाखण्डलस्य निखिलसुरासुरवन्दितवराहक्षेत्रविभूषणस्य शेषाचलगरुडाचलवृषभाचलनारायणाचलाञ्जनाचलादिशिखरिमालाकुलस्य नादमुखबोधनिधिवीधिगुणसाभरणसत्त्वनिधितत्त्वनिधिभक्तिगुणपूर्ण श्रीशैलपूर्णगुणवशं वद परमपुरुषकृपापूर विभ्रमदतुङ्गशृङ्गगणद्गगनगङ्गासमालिङ्गितस्य सीमातिगगुणरामानुजमुनिनामाङ्कितबहुभूमाश्रयसुरधामालयवनरामायतवनसीमापरिवृत विशङ्कटतटनिरन्तरविजृम्भितभक्तिरस निर्झरानन्तार्याहार्यप्रस्रवणधारापूरविभ्रमद सलिलभरभरितमहातटाकमण्डितस्य कलिकर्दममलमर्दनकलितोद्यमविलसद्यमनियमादिममुनिगणनिषेव्यमाण प्रत्यक्षीभवन्निजसलिलमज्जननमज्जननिखिलपापनाशनपापनाशनतीर्थाध्यासितस्य मुरारिसेवकजराधिपीडितनिरार्तिजीवननिराशभूसुरवरातिसुन्दर सुराङ्गनारतिकराङ्गसौष्ठवकुमारताकृति कुमारतारकसमापनोदयदनूनपातकमहापदामयविहापनोदित सकलभुवनविदितकुमारधाराभिधानतीर्थाधिष्ठितस्य धरणितलगतसकलहतकलिलशुभसलिलगतबहुलविविधमलहति चतुररुचिरतरविलोकनमात्रविदलितविविधमहापातकस्वामि पुष्करिणी समेतस्य बहुसङ्कटनरकावटपतदुत्कटकलिकङ्कटकलुषोद्भटजनपातकविनिपातकरुचिनाटक करहाटककलशाहृतकमलारतशुभमज्जनजलसज्जनभरित निजदुरितहतिनिरतजनसततनिरर्गलपेपीयमानसलिलसम्भृतविशङ्कटकटाहतीर्थविभूषितस्य एवमादिमभूरिमञ्जिमसर्वपातकगर्वहापकसिन्धुडम्बरहारिशम्बर विविधविपुलपुण्यतीर्थनिवहनिवासस्य श्रीमतो वेङ्कटाचलस्य शिखरशेखरमहाकल्पशाखी खर्वी भवदति गर्वी कृतगुरुमेर्वीशगिरिमुखोर्वीधरकुलदर्वी करदयितोर्वीधरशिखरोर्वी सतत सदुर्वी कृतिचरणघनगर्वचर्वण निपुणतनुकिरणमसृणितगिरिशिखरशेखरतरुविकरतिमिरः वाणीपतिशर्वाणी दयितेन्द्राणीश्वरमुखनाणी योरसवेणी निभशुभवाणी नुतमहिमाणी यस्तरकोणी भवदखिलभुवनभवनोदरः वैमानिकगुरुभूमाधिकगुणरामानुजकृत धामाकरकरधामारिकरललामाच्छकनकदामायितनिजरामालय नवकिसलयमयतोरणमालायितवनमालाधरः कालाम्बुदमालानिभनीलालकजालावृतबालाब्जसलीलामल फालाङ्कसमूलामृतधाराद्वयावधीरण धीरललिततरविशदतरघनघनसारमयोर्ध्वपुण्ड्ररेखाद्वयरुचिरः सुविकस्वरदलभास्वरकमलोदरगतमेदुरनवकेसरततिभासुर परिपिञ्जरकनकाम्बरकलितादरललितोदरतदालम्बजम्भरिपुमणिस्तम्भ गम्भीरिमदम्भस्तम्भसमुज्जृम्भमाणपीवरोरुयुगल तदालम्बपृथुलकदलीमुकुलमदहरणजङ्घालजङ्घायुगलः नव्यदलभव्यकलपीतमलशोणिमलसन्मृदुल सत्किसलयाश्रुजलकारिबलशोणतलपदकमलनिजाश्रयबलबन्दीकृत। शरदिन्दुमण्डली विभ्रमदादभ्रशुभ्रपुनर्भवाधिष्ठिताङ्गुलीगाढनिपीडितपद्मावनः। जानुतलावधिलम्बिविडम्बितवारणशुण्डादण्डविजृम्भितनीलमणिमयकल्पकशाखा विभ्रमदायि। मृणाललतायतसमुज्ज्वलतरकनकवलयवेल्लितैकतरबाहुदण्डयुगलः। युगपदुदितकोटिखरकरहिमकरमण्डलजाज्वल्यमान सुदर्शन पाञ्चजन्यसमुत्तुङ्गितशृङ्गावरबाहुयुगलः। अभिनवशानसमुत्तेजितमहामहानीलखण्डमदखण्डननिपुण नवीनपरितप्तकार्तस्वरकवचित महनीयपृथुलसालग्रामपरम्परागुम्भितनाभिमण्डलपर्यन्त लम्बमानप्रालम्बदीप्तिसमालम्बितविशालवक्षस्थलः। गङ्गाझरतुङ्गाकृतिभङ्गावलिभङ्गावह सौधावलिबाधावह धारानिभहारावलि दूराहतगेहान्तरमोहावह महिममसृणितमहातिमिरः। पिङ्गाकृतिभृङ्गारुनिभाङ्गारदळाङ्गामलनिष्कासितदुष्कार्यघनिष्कावलि दीपप्रभनीपच्छवितापप्रदकनकमालिकापिशङ्गितसर्वाङ्गः। नवदलितदळवलितमृदुललितकमलततिमदविहति चतुरतर पृथुलतर सरसतर कनकसरमयरुचिकण्ठिकाकमनीयकण्ठः। वाताशनाधिपतिशयनगमनपरिचरणरतिसमेताखिलफणधरततिमतिकर कनकमयनागाभरणपरिवीताखिलाङ्गावगमितशयन भूताहिराजजातातिशयः। रविकोटीपरिपाटीधरकोटीरपताटीकितपाटीरसधाटीधर मणिगणकिरणविसरणसततविधुततिमिरमोहगर्भगेहः। अपरिमितविविधभुवनभरिताखण्डब्रह्माण्डमण्डलपिचण्डिलः। आर्यधुर्यानन्तार्यपवित्रखनित्रपातपात्रीकृत निजचुबुकगतव्रणकिणविभूषणवहनसूचितश्रितजनवत्सलतातिशयः। मड्डुडिण्डिमठमरुजर्जरकाहलीपटहावली मृदुमर्दलाशि मृदङ्गदुन्दुभिः ढक्किकामुखहृद्यवाद्यक मधुरमङ्गलनादमेदुरविसृमरसरसगानरसरुचिरसन्ततसन्तन्यमान नित्योत्सवपक्षोत्सवमासोत्सव संवत्सरोत्सवादिविविधोत्सवकृतानन्दः। श्रीमदानन्दनिलयविमानवासः। सततपद्मालयापदपद्मरेणुसञ्चितवक्षस्थलपटवासः। श्रीश्रीनिवासः सुप्रसन्नो विजयताम्। नाटारभिभूपालबिलहरिमायामाळवगौळायसावेरी सावेरी शुद्ध सावेरी देवगान्धारी धन्यासी बेगड हिन्दूस्तानी कापी तोडी नाटकुरञ्जी श्रीरागसहन अठान सारङ्गी दर्बारुपन्तु वराळी वराळी कल्याणी पूर्वी कल्याणी यमुना कल्याणी हुसेनी जञ्झोटी कौमारी कन्नडखरहरप्रिया कलहंसनादनामक्रिया मुखारी तोडी पुन्नागवराळी काम्भोजी भैरवी यदुकुलकाम्भोजी आनन्दभैरवी शङ्कराभरणमोहनरे गुप्ती सौराष्ट्री नीलाम्बरी गुणक्रिया मेघगर्जनी हंसध्वनी शोकवराळी मध्यमावती जञ्जुरुटी सुरटी द्विजावन्ती मलयाम्बरी काफी परसुधनासरी देशिकतोडी आहिरि वसन्तगौळी सन्तु केदारगौळा कनकाङ्गी रत्नाङ्गी गानमूर्ती। वनस्पति वाचस्पति दानवती मानरूपी सेनापति हनुमत्तोडी धेनुका नाटकप्रिया कोकिलप्रिया रूपवती गायकप्रिया वकुलाभरणचक्रवाकसूर्यकान्तहाटकाम्बरी झङ्कारध्वनि नटभैरवी गीर्वाणी हरिकाम्भोजिधीरशङ्कराभरण नागानन्दिनी यागप्रिया विसृमरसरसगानरसेत्यादिसन्ततसन्तन्यमान नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादिविविधोत्सवकृतानन्दः श्रीमदानन्दनिलयवासः सततपद्मालया पदपद्मरेणुसञ्चितवक्षस्थलपटवासः श्रीश्रीनिवासः सुप्रसन्नो विजयताम्। श्री अलर्मेल्मङ्गा समेत श्री श्रीनिवासस्वामी सुप्रीतः सुप्रसन्नो वरदो भूत्वा पनसपाटलीपालाशबिल्वपुन्नागचूतकदली चन्दनचम्पकमञ्जुलमन्दारहिञ्जुलादि तिलकमातुरुङ्गनारिकेळक्रौञ्चाशोकमाधूकामलकहिन्दुक नागकेतकपूर्णकुन्दपूर्णगन्धरसकन्दवनवञ्जुळ खर्जूरसालकोविदारहिन्तालपनसविकटवैकसवरुणतरुघमरण विचुळङ्काश्रद्धयक्षवसुधवर्माधमन्त्रिणी तिन्त्रिणी बोधन्यग्रोधघटपटलजम्बूमतल्ली वसति वासति जीवनी पोषणी प्रमुख निखिलसन्दोहतमालमालामहितविराजमान चषकमयूरहंसभारद्वाजकोकिलचक्रवाक कपोतगरुडनारायण नानाविधपक्षिजातिसमूह ब्रह्मक्षत्रियवैश्यशूद्रनानाजात्युद्भवदेवता निर्माण माणिक्यवज्रवैढूर्यगोमेधिकपुष्यराग पद्मरागेन्द्रप्रवाळमौक्तिकस्फटिकहेमरत्नखचित धगद्धगायमानरथगजतुरगपदातिसेवासमूह भेरीमर्दलमुरवकझल्लरी शङ्खकाहळमृत्यगीतताळवाद्य कुम्भवाद्य पञ्चमुखवाद्य अहमी मार्गन्नटीवाद्यविटिकुन्तलवाद्य सुरटी चौण्डोवाद्यतिमिलकविताळवाद्य तक्कराग्रवाद्यघण्टाताडन ब्रह्मताळसमताळकोट्टरीताळढक्करीताळयक्काळ धारावाद्यपटहकांस्यवाद्य भरतनाट्यालङ्कारकिन्नरकिं पुरुषरुद्रवीणा मुखवीणा वायुवीणा तुम्बुरुवीणा गान्धर्ववीणा नारदवीणा स्वरमण्डलरावणहस्तवीणास्तक्रियालङ्क्रियालङ्कृतानेकविधवाद्य वापीकूपतटाकादिगङ्गा यमुना रेवा वरुणा शोणनदी शोभनदी सुवर्णमुखी वेगवती वेत्रवती क्षीरनदी बाहुनदी गरुडनदी कावेरी ताम्रपर्णी प्रमुखा महापुण्यनद्यः सजलतीर्थैः सहोभयकूलङ्गत सदा प्रवाह ऋग्यजुस्सामाथर्वणवेदशास्त्रेतिहासपुराणसकलविद्याघोष भानुकोटिप्रकाशचन्द्रकोटिसमान नित्यकल्याणपरम्परोत्तरोत्तराभिवृद्धिर्भूयादिति। भवन्तो महान्तोऽनुगृह्णन्तु। ब्रह्मण्यो राजा धार्मिकोऽस्तु। देशोऽयं निरुपद्रवोऽस्तु। सर्वे साधुजनाः सुखिनो विलसन्तु। समस्तसन्मङ्गलानि सन्तु। उत्तरोत्तराभिवृद्धिरस्तु। सकलकल्याणसमृद्धिरस्तु। हरिः।